ଗୁଆ ହେ ଭିତରେ ଥିଲା। କୋନ ଦେମୁ କୋନ? ଇଆଡ଼େ ପାଇରେ। ବିଲେ ହଗିର ତାପି ଦେଇଛି। ନାଇଁ କପଡ଼ା ଟିକେ ଲଗେଇ ସବୁ। माचो गुण्यार्थ प्रदातभ्यं सम्पार्धते ओम श्रीयस्तते पुनराजन्तभ्यं सम्पार्धते ओम प्रेक्षणं प्रेक्षणं दीपसुद्दीपकृतां धूपं स्वाहा धूपदीपां तुभ्यं सम्पार्धते ॐ चन्द्रमानसजातं स्वाहा धूपदीपां तुभ्यं सम्पार्धते ॐ। हिरण्यं गर्भगर्भस्तु हेमवसु अनन्तपुण्यवृतगतसन्ति प्रसुगन्धद्वारा दुर्धर्षाणि पुरुषाङ्करीक्षाणि ईश्वरी सपकण्ठनं धीनमुद्रां द्रव्यं नैवेद्यं स्वाहा नैवेद्यं स्वाहा नैवेद्यं माचो पुनराचमन्तभ्यां सम्पार्दते वनस्पतिर्गन्धव्यासमनोहराग्रमसदिवां धूपमेशानसबलं घण्टाकर्णविद्यागणहरप्रियकण्ठजस्य माणिकस्य तस्य देवस्य रक्षन्तु मम शरीरं येन बद्धबलराजदानवेन्द्र महासुरं तेन तां क्षमाला निजपतेन कुमारविद्यरूपाणमामि सर्वमादिकशरण्ये त्र्यम्बके गौरी नारायण नमस्ते तुभ्यं ହଁ, ଫାଟଲା ଯେ ଦୁଇଟା ଫାଟଲା। ଦେଖ, କୋନା କୋଣି ପୁଣି ଦେବା।